अकारान्तः पुंलिङ्गः रामशब्दः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः रामः रामौ रामाः संबोधन प्रथमा विभक्तिः हे राम हे रामौ हे रामाः द्वितीया विभक्तिः रामं रामौ रामान् तृतीया विभक्तिः रामेण रामाभ्यां रामैः चतुर्थी विभक्तिः रामाय रामाभ्यां रामेभ्यः पंचमी विभक्तिः रामात् रामाभ्यां रामेभ्यः षष्ठी विभक्तिः रामस्य रामयोः रामानां सप्तमी विभक्तिः रामे रामयोः रामेषु। इकारान्तः पुंलिङ्गः हरिशब्दः हरिः हरि हरयः हे हरे हे हरि हे हरयः हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हर्योः हरीणां हरौ हर्योः हरिषु। इकारान्तः पुंलिङ्गः पतिशब्दः पतिः पति पतयः हे पते हे पति हे पतयः पतिं पति पतीन् पत्या पतिभ्यां पतिभिः पत्ये पतिभ्यां पतिभ्यः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पति पत्युः पत्योः पतीनां पत्यौ पत्योः पतिषु। इकारान्तः पुंलिङ्गः सखि शब्दः सखा सखायौ सखायः हे सखे हे सखायौ हे सखायः सखायं सखायौ सखीन् सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सख्योः सखीनां सख्यौ सख्योः सखीषु। उकारान्तः पुंलिङ्गः गुरुशब्दः गुरुः गुरु गुरवः हे गुरो हे गुरु हे गुरवः गुरुं गुरु गुरून् गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुर्वोः गुरुषु। ऋकारान्तः पुंलिङ्गः दातृशब्दः दाता दातारौ दातारः हे दातः हे दातारौ हे दातारः दातारं दातारौ दातॄन् दात्रा दातृभ्यां दातृभिः दात्रे दातृभ्यां दातृभ्यः दातुः दातृभ्यां दातृभ्यः दातुः दात्रोः दातॄणां दातरि दात्रोः दातृषु। ऋकारान्तः पुंलिङ्गः पितृशब्दः पिता पितरौ पितरः हे पितः हे पितरौ हे पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु। ऐकारान्तः पुंलिङ्गः रै शब्दः राः रायौ रायः हे राः हे रायौ हे रायः रायं रायौ रायः राया राभ्यां राभिः राये राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः रायोः
रायां रायि रायोः रासु ओकारान्तः पुंलिङ्गः गो शब्दः गौः गावौ गावः हे गौः हे गावौ हे गावः गां गावौ गाः गवा गोभ्यां गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गवोः गवां गवि गवोः गोषु औकारान्तः पुंलिङ्गः ग्लौ शब्दः ग्लौः ग्लावौ ग्लावः हे ग्लौः हे ग्लावौ हे ग्लावः ग्लावं ग्लावौ ग्लावः ग्लावा ग्लौभ्यां ग्लौभिः ग्लावे ग्लौभ्यां ग्लौभ्यः ग्लावः ग्लौभ्यां ग्लौभ्यः ग्लावः ग्लावोः ग्लावां ग्लावि ग्लावोः ग्लौषु अजन्त स्त्रीलिंग प्रकरणम् आकारान्तः स्त्रीलिंगः रमा शब्दः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः रमा रमे रमाः संबोधन प्रथमा विभक्तिः हे रमे हे रमे हे रमाः द्वितीया विभक्तिः रमां रमे रमाः तृतीया विभक्तिः रमया रमाभ्यां रमाभिः चतुर्थी विभक्तिः रमायै रमाभ्यां रमाभ्यः पंचमी विभक्तिः रमायाः रमाभ्यां रमाभ्यः षष्ठी विभक्तिः रमायाः रमयोः रमानां सप्तमी विभक्तिः रमायां रमयोः रमासु इकारान्तः स्त्रीलिंगः मति शब्दः प्रथमा विभक्तिः मतिः मती मतयः हेमते हेमती हेमतयः मतिं मती मतीः मत्या मतिभ्यां मतिभिः मत्यै मतये मतिभ्यां मतिभ्यः मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्यां मतौ मत्योः मतिषु ईकारान्तः स्त्रीलिंगः नदी शब्दः नदी नद्यौ नद्यः हे नदी हे नद्यौ हे नद्यः नदीं नद्यौ नदीः नद्या नदीभ्यां नदीभिः नद्यै नदीभ्यां नदीभ्यः नद्याः नदीभ्यां नदीभ्यः नद्याः नद्योः नदीनां नद्यां नद्योः नदीषु ईकारान्तः स्त्रीलिंगः श्री शब्दः श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रिये श्रीभ्यां श्रीभ्यः श्रियाः श्रियः श्रीभ्यां श्रीभ्यः श्रियाः श्रियः श्रियोः श्रीणां श्रियां श्रियां श्री श्रियोः श्रीषु ईकारान्तः स्त्रीलिंगः स्त्री शब्दः स्त्री स्त्रियौ स्त्रियः हे स्त्री हे स्त्रियौ हे स्त्रियः स्त्रियं स्त्रीं स्त्रियौ स्त्रियः स्त्रीः स्त्रिया स्त्रीभ्यां स्त्रीभिः स्त्रियै स्त्रीभ्यां स्त्रीभ्यः स्त्रियाः स्त्रीभ्यां स्त्रीभ्यः
स्त्रियाः स्त्रियोः स्त्रीणां स्त्रियां स्त्रियोः स्त्रीषु उकारान्तः स्त्रीलिङ्गः धेनुशब्दः धेनुः धेनु धेनवः हे धेनो हे धेनु हे धेनवः धेनुं धेनु धेनूः धेन्वा धेनुभ्यां धेनुभिः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेन्वोः धेनूनां धेन्वां धेनौ धेन्वोः धेनुषु ओकारान्तः स्त्रीलिङ्गः वधू शब्दः वधूः वध्वौ वध्वः हे वधू हे वध्वौ हे वध्वः वधूं वध्वौ वधूः वध्वा वधूभ्यां वधूभिः वध्वै वधूभ्यां वधूभ्यः वध्वाः वधूभ्यां वधूभ्यः वध्वाः वध्वोः वधूनां वध्वां वध्वोः वधूषु ओकारान्तः स्त्रीलिङ्गः भू शब्दः भूः भुवौ भुवः हे भूः हे भुवौ हे भुवः भुवं भुवौ भुवः भुवा भूभ्यां भूभिः भुवै भुवे भूभ्यां भूभ्यः भुवाः भुवः भूभ्यां भूभ्यः भुवाः भुवः भुवोः भूनां भुवां भुवां भुवि भुवोः भूषु ऋकारान्तः स्त्रीलिङ्गः स्वश्रीशब्दः स्वसा स्वसारौ स्वसारः हे स्वसः हे स्वसारौ हे स्वसारः स्वसारं स्वसारौ स्वसृः स्वस्रा स्वसृभ्यां स्वसृभिः स्वस्रे स्वसृभ्यां स्वसृभ्यः स्वसुः स्वसृभ्यां स्वसृभ्यः स्वसुः स्वस्रोः स्वसॄणां स्वसरि स्वस्रोः स्वसृषु ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः माता मातरौ मातरः हे मातः हे मातरौ हे मातरः मातरं मातरौ मातृः मात्रा मातृभ्यां मातृभिः मात्रे मातृभ्यां मातृभ्यः मातुः मातृभ्यां मातृभ्यः मातुः मात्रोः मातॄणां मातरि मात्रोः मातृषु அஜந்த நபும்சகலிங்க பிரகரணம். இந்த சப்தங்கள்ல திருத்தியா விபக்தியிலேருந்து புல்லிங்கம் மாதிரி எடுத்துக்கணும். நான் இப்போ அடியன் சேமிக்கும் போது உங்களுக்கு ஈஸியா அது புரியும். அகாராந்தः நபும்சகலிங்கः பல சப்தः பிரதம் ஏகவச்சனம் द्विवचनं बहुवचनं பிரதமா விபக்திः फलं फले फलानि संबोधन प्रथमा विभक्तिः हे फल हे फले हे फलानि द्वितीया विभक्तिः फलं फले फलानि तृतीया विभक्तिः फलेन फलाभ्यां फलैः चतुर्थी विभक्तिः फलाय फलाभ्यां फलेभ्यः पंचमी विभक्तिः फलात् फलाभ्यां फलेभ्यः षष्ठी विभक्तिः फलस्य फलयोः फलानां सप्तमी विभक्तिः फले फलयोः फलेषु
इकारान्तः नपुंसकलिङ्गः वारि शब्दः वारि वारिणी वारिणी हेवारे हेवारी हे वारिणी हे वारिणी वारि वारिणी वारिणी वारिना वारिभ्यां वारिभिः वारिणे वारिभ्यां वारिभ्यः वारिणः वारिभ्यां वारिभ्यः वारिणः वारिणोः वारीणां वारिणी वारिणोः वारिषु इकारान्तः नपुंसकलिङ्गः दधि शब्दः दधि दधिनी दधीनि हे दधे हे दधि हे दधिनी हे दधीनि दधि दधिनी दधीनि दध्ना दधिभ्यां दधिभिः दध्ने दधिभ्यां दधिभ्यः दध्नः दधिभ्यां दधिभ्यः दध्नः दध्नोः दध्नां दध्नि दाधानि दध्नोः दधिषु इकारान्तः नपुंसकलिङ्गः शुचि शब्दः शुचि शुचिनी शुचीनि हे शुचे हे शुचि हे शुचिनी हे शुचीनि शुचि शुचिनी शुचीनि शुचिना शुचिभ्यां शुचिभिः शुचिने शुचये शुचिभ्यां शुचिभ्यः शुचिनः शुचेः शुचिभ्यां शुचिभ्यः शुचिनः शुचेः शुचिनोः शुच्योः शुचीनां शुचिनि शुचौ शुचिनोः शुच्योः शुचिषु उकारान्तः नपुंसकलिङ्गः मधु शब्दः मधु मधुनि मधूनि हे मधो हे मधु हे मधुनि हे मधूनि मधु मधुनि मधूनि मधुना मधुभ्यां मधुभिः मधुने मधुभ्यां मधुभ्यः मधुनः मधुभ्यां मधुभ्यः मधुनः मधुनोः मधूनां मधुनि मधुनोः मधुषु उकारान्तः नपुंसकलिङ्गः गुरु शब्दः गुरु गुरुणी गुरूनि हे गुरो हे गुरु हे गुरुणी हे गुरूनि गुरु गुरुणी गुरूनि गुरुणा गुरुभ्यां गुरुभिः गुरुने गुरवे गुरुभ्यां गुरुभ्यः गुरुणः गुरोः गुरुभ्यां गुरुभ्यः गुरुणः गुरोः गुरुणोः गुर्वोः गुरूणां गुरुणि गुरौ गुरुणोः गुर्वोः गुरुषु ऋकारान्तः नपुंसकलिङ्गः दातृशब्दः दातृ दातृणी दातॄनि हे दातः हे दातृ हे दातृणी हे दातॄनि दातृ दातृणी दातॄनि दातॄणां धात्रा दातृभ्यां दातृभिः दातृणे दात्रे दातृभ्यां दातृभ्यः दातृणः दातुः दातृभ्यां दातृभ्यः दातृणः दातुः दातृणोः दात्रोः दातॄणां दातृणि दातरि दातृणोः दात्रोः दातृषु இதுவரைக்கும் அஜந்த புல்லிங்க அஜந்த ஸ்திரீலிங்க அஜந்த நபும்சகலிங்க பிரகடனங்கள் இருக்கக்கூடிய சப்தங்கள் எல்லாம் வாசிச்சிருக்கோம். இத்தோட இன்றைய வகுப்பு நிறைவடைகிறது.